श्री गणेशाय नमः। ओम अस्य श्री बटुकभैरवनामाष्ट शतकापदुद्धारणस्तोत्रमन्त्रस्य बृहदारण्यकऋषिः श्री बटुकभैरवो देवता अनुष्टुप्छन्दः ह्रीं बीजं बटुका इति शक्तिः प्रणवकिलकम् अभीष्टसिद्ध्यर्थे पाठे जपे विनियोगः। अथ ध्यानम् करकलितकपाल कुण्डलेर्दण्डपाणिर्तरुणतिविरनीलं व्यालयज्ञोपवीति क्रतुसमयसपरे च विघ्नविच्छेदहेतुर्जयति बटुकनाथ सिद्धिदस्साधकानाम् अतितीक्ष्णमहाकाय कल्पान्ते दहनोपम भैरवाय नमस्तुभ्यम् अनुज्ञां दातुमर्हसि। ह्रीं रौं नमः शिवाय। ॐ भैरवो भूतनाथश्च भूतात्मा भूतभावनः क्षेत्रज्ञः क्षेत्रपालश्च क्षेत्रदक्षत्रियो विराट् श्मशानवासी मासांसि खरपरासि स्मरान्तकृत् रक्तपप्पानपसिद्धः सिद्धिदः सिद्धसेवितः कंकालः कालसमनः कलाकाष्ठतनुः कविः त्रिनेत्रो बहुनेत्रश्च तथा पिङ्गललोचनः शूलपाणि खड्गपाणि कंकाले धूम्रलोचनः अभिरुर्भैरवीनाथो भूतपो योगिनीपतिः धनदो धनहारी च धनवान् प्रतिभानवान् नागहारो नागकेशो व्योमकेश कपालभृत् कालः कपालमाली च कमनीय कलानिधिः त्रिलोचनो जलन्नेत्र स्त्रिसिकी च त्रिलोकपः त्रिनेत्र तनयो डिम्बः शान्तः शान्त जनप्रियः बटुको बहुवेशश्च खट्वाङ्गवरगारकः भूताध्यक्षः पशुपतिर्भिक्षुकः परिचारकः धूर्तो दिगम्बरः सौरिर्हरिणः पाण्डुलोचनः प्रशान्तः शान्तिदः सिद्धः शङ्करप्रियबान्धवः अष्टमूर्तिनिधीशश्च ज्ञानश्चक्षुः तपोमयः अष्टाधारः षडाधारः सर्पयुक्तः शिखीशका भूधरो भूधराधीशो भूपतिर्भूधरात्मजः कंकालधारी मुंडी च नागयज्ञोपवीतिकः जृम्भणो मोहनस्तंभी मारणक्षोभणस्तथा शुद्धो नीलाञ्जनप्रख्यो दित्यः मण्डभूषितः बलिभुङ्नाथो बालो बालपराक्रमः शर्वापत्तारणो दुर्गो दुष्टभूतनिषेवितः कामी कलानिधिः कान्तः कामिनीव सकृद्वशी सर्वसिद्धिप्रदो वेद्य प्रभुर्विष्णुरिति वहि। अष्टोत्तरशतं नाम्नां भैरवस्य महात्मनः मया ते कथितं देवी रहस्यं सर्वकामिकं य इदं पठते स्तोत्रं नामाष्टशतमुत्तमं न तस्य दुरितं किञ्चित् न च भूतभयं तथा न च मारीभयं तस्य ग्रहराज्यं भयं तथा न शत्रुभ्यो भयं किञ्चित् प्राप्नुयान्मानवः क्वचित् पातकानां भयं नैव यपठे स्तोत्रमुत्तमं मारीभये राजभये तथा चोराग्निजे भये औत्पातिकभये चैव तथा दुःस्वप्नजे भये बन्धने च तथा घोरे पठे स्तोत्रमनुत्तमं सर्वं प्रशमय मां याति भैरवं भयं भैरवकीर्तनात् एकादशसहस्रं तु पुरश्चरणमुच्यते यस्त्रिसन्ध्यां पठेत् देवी संवत्सरमतन्द्रितः ससिद्धिमाप्नुयादिष्टां दुर्लभामपि मानवैः षड्मासाद्भूमिकामस्तु जपित्वा प्राप्नुयान्महीं राजशत्रुविनाशाय जपित्मासाष्टकं यदि रात्रौ वारत्रयं मृत्यो राजानं वसमायेत् धनार्थं च सुतार्थं च दारार्थं यस्तु मानवः पठेन्मासत्रयं देवी वारमेकं तथा निशि धनपुत्रान् सदा दारान् प्राप्नुयान्नात्र संशयः रोगी रोगात् प्रमुच्येत बद्धो मुच्येत बन्धनात् भीतो भयात् प्रमुच्येत देवी सद्यो न संशयः निगडश्चापि यो बद्ध कारागृह निपातितः शृङ्खलाबन्धनं प्राप्त पठेच्चेदं दिवानिशि यान्यान् समीहते कामान् तान् प्राप्नोति निश्चितम् अप्रकाश्यमिदं गुह्यं न देयं यस्य कस्यचित् शुकुलीनाय शान्ताय रजभेदं भवर्जिने दध्या स्तोत्रमिदं पुण्यं सर्वकामफलप्रदम् इति श्रुत्वा ततो देवी नामाष्टशतमुत्तमं संतोषं परमं प्राप्य भैरवस्य प्रसादतः
भैरवस्य प्रसन्ना भूत् सर्वलोकमहेश्वरी भैरवस्तु प्रयुष्टो भूत् सर्वज्ञ परमेश्वर जजाप परया भक्त्या सदा सर्वेश्वरेश्वरी। जय जय श्री रुद्रयामले तंत्रे आपदुद्धारण नाम भैरवस्तोत्र। ओम ह्रीं बटुकाय आपदुद्धारणाय कुरु कुरु बम बटुकाय ह्रीं। ओम नमः शिवाय। शिवार्पणमस्तु।